साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम भाष्यं पठामि। लोकपालानां सृष्ट्यर्थं विराट पुरुषस्य सृष्टिः। आदौ सर्वप्राणि कर्म फलो सर्वप्राणि कर्म फल सर्वप्राणि कर्मफल उपादानाधिष्ठानभूतान्। सर्वेषां प्राणिनां यानि कर्मफलानि सन्ति तानि कर्मफलानि कुत्र भवन्ति? उपादानम् इत्युक्ते तेषाम् एकत्रीकरणं कुत्र भवति? अधिष्ठानभूतं लोके भवति। एकत्रीभवनम् इत्यस्य अर्थः तत् लोकानां कर्मणां फलं लोकरूपेण अनुभूयते। अतएव ते कति चतुरो लोकाः अत्रोक्ताः, क्वचित् कतिपय अधिकलोकाः क्वचित् न्यूनलोकाः उच्यन्ते, किन्तु सर्वेपि अत्र अन्तर्भवन्त्येव। चतुरो लोकान् सृष्ट्वा लोकसृष्टेरनन्तरं सः ईश्वरः पुनरेव ईक्षत। अत्र पश्य, पुनरेव ईक्षत। अत्र प्रक्रियायां पश्य, एकदा ईक्षित्वा पञ्चभूतानि सृजति, पुनरेकदा ईक्षित्वा किमपि अन्यत् सृजति। एवम् अंशतः पुनः पुनः ईक्षित्वा किमपि अंशं सृजति, पुनरीक्षित्वा किमपि अंशं, पुनरीक्षित्वा किमपि अंशम्। एवम् अंशांशतः क्रमेण सृजति इति न तात्पर्यं। तत्तु कथनरीतिरेव। तत्तु कथनरीतिः प्रक्रिया उच्यते। तात्पर्यं तु सर्वमपि परमात्मा स ईक्षणपूर्वकम् असृजत् इत्येव तात्पर्यं। शनैः शनैः ईक्षते इति अंशतः क्रमेण सृजति इति न तात्पर्यं। सामान्येन जनाः एवमेव मन्यन्ते, इंडालजिस्ट् जनाः। अंशतः सृष्ट्वा पुनः अनेकवारम् ईक्षित्वा किञ्चित् एवं सृजति किम्? तथा न सृजति। सर्वमपि जगत् एकदैव देशकालादिसमेतं। तथा चेत् किं भवति? आदौ ईक्षणमेव आंशिक ईक्षणं भवति, पूर्ण ईक्षणं न भवति। तथा चेत् दोषः कः? पश्य, अनन्तरं च सृष्टिः कालेन क्रमेण जायते इति अर्थो भवति। कालेन जायते, क्रमेण जायते इति। किन्तु कालः क्रमः अपि क्रमरूपकालोऽपि जगदन्तर्गतो न वा? सोऽपि जगदन्तर्गतः। तर्हि आदौ कालं सृष्ट्वा अनन्तरं जगत् सृजति, अथवा सृष्टेः पृथक् कालं सृजति? कालः जगत्तः पृथक् कालः कथं वर्तते? ज्ञातृज्ञेयादिद्वैतभेदं विना कालः कथम् अनुभूयते? कालः जगदन्तर्गतः, जगत् समेतमेव, जगत् समेतः एव कालः अनुभूयते। कालः पदार्थान् विहाय, ज्ञातृज्ञेयसम्बन्धं विहाय कालः पृथक् नानुभूयते। अतएव कस्यचित् पूर्वसृष्टिः अन्यस्य च अनन्तरसृष्टिः एवम् अनुभवे न सिद्ध्यति। अतएव एतत् सर्वं कथम् अवगन्तव्यम्? एकदैव ईक्षणं। यद्यपि कथनकाले अनेकवारम् ईक्षणमुक्तं, किन्तु सर्वमपि ईक्षणम् एकमेव। सृष्टिरपि सर्वापि एका एव। एवम् अवगन्तव्यम्। ईश्वरः पुनरेव ईक्षत। पुनरीक्षित्वा किं करोति? इमे नु ते लोकाः। ईक्षित्वा पश्यति, ओ अधुना लोकाः सन्ति, इमे लोकाः इति। अत्र ईक्षणस्य तात्पर्यं केवलं दर्शनमेव, सृष्टानां दर्शनं, न तु नूतनसङ्कल्पः। सृष्टानां दर्शनमेव। ओ इमे लोकाः उत्पन्नाः इति सन्तुष्टो अभूत्। लोकान् दृष्ट्वा सन्तुष्टो जातः। इमे नु ते
अम्बप्रभृतयः मया सृष्टाः लोकाः इति लोकान् दृष्ट्वा सन्तुष्टो भवति। इमेनु लोकाः अम्बप्रभृतयः मया सृष्टाः लोकाः। किन्तु यदि लोक परिपालयितृवर्जिताः विनश्येयुः, यदि एते लोकाः परिपालयितृवर्जिताश्चेत् लोके किं किम् अपेक्षितं? मुख्यतया त्रयो विषयाः अपेक्षिताः। किं तत्? लोक इत्युक्ते भोगपदार्थास्तत्र सन्ति, भोगपदार्थाः अपेक्षिताः। तत् भोक्तारः अपेक्षिताः, जीवाः। जीवैर्विना लोकः किमर्थं? लोकः किमर्थः? अत एव जीवानां सुखदुःखादि उपभोगायैव लोकाः सृष्टाः, लोकपदार्थाः, लोकस्थपदार्थाः। लोकस्थपदार्थाः भोग्याः, अत एव भोक्तारः जीवाः अपेक्षिताः। जीवाः कर्म कृत्वैव लोकान् प्राप्नुवन्ति, अत एव कर्माणि स्रष्टव्यानि। कर्माणि स्रष्टव्यानि, कर्मफलसम्बन्धोऽपि स्रष्टव्यः। अत एव जीवाः, लोकाः, कर्माणि, कर्मफलसम्बन्धश्च, एतत् सर्वम् अपेक्षितम्। एतस्य सर्वस्य सृष्टिकर्ता आदौ सिद्ध्येत्। सृष्टिकर्ता स्वयं स्थित्वा एवं सर्वं सृजति इत्यर्थः। अत्र पश्य, लोकाः अन्योपि विषयः। लोके किं भवति? भोगाः भवन्ति। ते भोगाः कैरनुभूयन्ते? जीवैरनुभूयन्ते। किन्तु कस्य जीवस्य को भोगः? अनेके जीवाः आयान्ति चेत्, अनेके जीवाः आयान्ति, भोगाः अनेके भवन्ति। तर्हि को जीवः कं भोगम् अनुभवेत्? कियन्तं कालम् अनुभवेत्? को जीवः कम् अनुभवम् अनुभवेत्, कियन्तं कालं? तत्र स नियमः, तं नियमं कः पश्यति? नियमस्य पालकः। यो जीव आयाति चेत् तस्मै इमं भोगं दद्यात्, नान्यं दद्यात्। कञ्चित् कालं तत्र तिष्ठेत्, तत्रस्थ भोगानां व्यवस्था कुर्यात्। व्यवस्था कुर्यात् किल? यो यस्तस्य भोगपदार्थान् ददाति, अनुभवाय ददाति। अत एव एवं यो व्यवस्थाकारी तद् लोकपालको भवति। लोकपालकः इन्द्रादिदेवाः लोके स्थित्वा किं कुर्वन्ति? लोकं पालयन्ति। पालयन्ति इत्युक्ते एवं व्यवस्थां कुर्वन्ति। कस्य जीवस्य को अनुभवः, कियन्तं कालं भवेत् इत्येवम्। अत एव अम्बप्रभृतयः मया सृष्टाः लोकाः परिपालयितृवर्जिताः विनश्येयुः। परिपालयितारः परिपालकाः, परिपालकानाम् अभावेन, वर्जिताः इत्युक्ते परिपालकानाम् अभावेन विनश्येयुः। परिपालकाः के? व्यवस्था विधायिनः। विधायी इत्युक्ते कर्ता, विधायकाः इत्युक्ते कर्तारः। व्यवस्था विधायकाः, व्यवस्था कर्तारः। व्यवस्थाकर्तारः न सन्ति चेत् कस्यचिदपि गृहस्वामी भवेत्, तस्य सेवकाः भवेयुः, स्टाफ् भवेत्। गृहस्थ स्वामी भवेत्, तस्य सेवकाः भवेयुः। तेषाम् अभावे गृहन्नाम काचन व्यवस्था। व्यवस्था इत्युक्ते व्यवस्थिततया तत्र अत्र जलं भवति, अत्र स्नानं भवति, अत्र पूजा भवति, अत्र भोजनं क्रियते, अत्र पाकः क्रियते, अत्र उपविश्य भोजनं क्रियते, भोजनानन्तरं पात्राणाम् अत्र क्षालनं भवति, अत्र उपवेशनम्, अत्र निद्राणम्, अत्र निद्रा भवति। एवं व्यवस्थितरूपेण पदार्थाः लभेरंश्चेत् तत्र स्थित्वा सुखेन उपभोक्तुं शक्यते। व्यवस्था करणीया, व्यवस्थापकः कश्चन भवेत्। अत एव लोकस्य व्यवस्थापकाः लोकपालकाः। अत एव
अष्टदिक्पालकाः इति वयं लोकपालकानपि पूजयामः। यमस्य पूजा भवति, लोकपालकानां पूजा भवति। अस्मत् संस्कृतौ गृहनिर्माणं यदा भवति वास्तुदेवता शिवः, शिवस्य पूजा भवति, लोकपालानामपि पूजा भवति, लोकपालानामपि पूजा भवति। कुतः? तेषाम् अनुग्रहेणैव ते पदार्थाः तिष्ठन्ति। लोकपालाः लोके स्थित विविधपदार्थानां रक्षकाः, संयोजकाः, पुनः समर्पकाश्च। तान् आदौ रक्षन्ति, व्यवस्थां कुर्वन्ति, अपेक्षितसमये आनीय दास्यन्ति, समाप्ते चति पुनर्नूतनम् आनयन्ति। एवं कश्चन व्यवस्थापकः भवेयुः। तथा भूलोके अपि पदार्थानां व्यवस्था भवेन्न वा? राजा वर्णव्यवस्थां रक्षति। वर्णव्यवस्था नाम का? मनुष्यैः अपेक्षितविविधपदार्थानाम् उत्पत्तिः, रक्षणं, पुनः किं तत् उत्पत्तिः, रक्षणं, तत्र परिवहनञ्च। परिवहनं मीन्स् क्यारियिङ्ग् देम्। परिवहनं तत्र ते आनीय गृहे अपि रक्षन्ति, गृहे अपि पुनः सुखोपभोगार्थं तत् व्यवस्थां कुर्वन्ति। गृहमपि व्यवस्था, ग्रामोपि व्यवस्था, देशोपि व्यवस्था। लोकवदेव राष्ट्रम् अथवा देशो वा व्यवस्था भवति। राष्ट्रव्यवस्था, राजा भवति, परिपालकाः भवन्ति, एवं सर्वं। तत्र मिलिटरी अपि, सैन्यमपि भवति। कश्चन चोरः, अन्तश्चोराः, बाह्यचोराः द्विविधाः सन्ति। अन्तश्चोराः अन्यैः सम्पादितं गृहीत्वा नाशयन्ति अथवा स्वयं उपभुञ्जते, अन्यस्य अपहृत्य उपभुञ्जते। तत्र न्यायस्य रक्षणार्थम् अन्तश्चोराणां निग्रहणपूर्वकं न्यायस्य रक्षणं भवेत्। पुनः बाह्यचोराः इत्युक्ते बाह्यचोराः अन्यराजानः, ते आगत्य अत्रस्थजनान् पीडयन्ति, धनादिकं गृह्णन्ति। एवं विविधचोरेभ्यः यः रक्षणं करोति स एव रक्षां विदधाति, स एव राजा नाम लोकपालकः। अस्य लोकस्य पालकः राजा, तस्य स्टाफ् समेतं, तस्य सेवकैः सह रक्षणं विदधाति। तथा स्वर्गादिलोकेषु अपि लोकपालकाः सन्ति। एते लोकाः इत्युक्ते भोगपदार्थानां व्यवस्थाविधायकाः ते लोकपालाः। एवं भोग्यपदार्थाः लोकपालकाः, उभावपि तेनैव ईश्वरेण सृष्टाः। अत एव ईश्वरः एव कर्मफलदाता। स्वकीयलोकपालैः सह लोकपालानां साहाय्येन एवं अस्माकं कर्मफलं ददाति। अत एव लोकपालानाम् अभावे किं भवति? लोकः विनश्यति। कथं विनश्यति? व्यवस्था न भवति। व्यवस्था अभावे तत्रस्थाः जनाः चोराः भवन्ति। चोराः इत्युक्ते अन्यायेन अन्यस्य भोगं गृह्णन्ति, अधिकमात्रेण गृह्णन्ति। तेन कस्यचित् न लभ्यते, कस्यचिदेव अधिकमात्रेण लभ्यते। अव्यवस्था भवति। अत एव अव्यवस्था विनिवारणाय लोकस्य विनाशन विनिवारणाय, यथा लोकस्य नाशो न भवेत् तथा लोकरक्षा विधेयः। ते परिपालकाः लोकपरिपालकाः भवन्ति। एते लोकपरिपालकाः अपि पूज्या एव। यथा स्वर्गपालकाः पूज्याः, तथा मनुष्यलोकपालकाः अपि पूज्या भवन्ति।
अत एव परस्परम् आदरो भवेत्। परस्परपीडनं अन्यस्य हस्ते भोगपदार्थाः सन्ति, तं पीडयित्वा भोगान् अपहृत्य अनुभवति। तेन किं भवति? व्यवस्था भवति किं समाजे? पापमेव खादति तादृशपुरुषः। अन्यस्य अपहरति, स्वयम् उपभुङ्क्ते, एवं पापीयान् भवति सः। व्यवस्था समाजे न भवति। अत एव पुण्यपापव्यवस्था अस्ति समाजे। परस्परम् आदरपूर्वकं कुर्युः। यत्र एकदेशः अन्यं देशं किं करोति? आक्रामति। एकः राजा देशान्तरम् आक्रम्य देशजनानां सम्पत् अपहृत्य, सम्पदम् अपहृत्य अनुभवति चेत् स चोरो भवति, जनाः पीडिताः भवन्ति। कश्चन अन्यदेशम् आक्रामेत्, तस्य सम्पदम् अपहरेत्, तान् जनांश्च सेवकान् विदध्यात्। इयं प्रक्रिया चोरप्रक्रिया। इयं प्रक्रिया चोरप्रक्रिया। चोरः अन्यं देशम् आक्रम्य तस्य सम्पदं विविधसम्पद, निर्मितानि गृहाणि सन्ति, तत्र भोगयोग्याः पदार्थाः सन्ति, कृषिकार्येण उत्पादिताः पदार्थाः सन्ति। कुत्रचिदपि बैबल् ग्रन्थे वा कुरान् ग्रन्थे वा कृषिकार्यं कथं कार्यं, वस्त्राणि कथम् उत्पादयितव्यानि, गृहं कथं निर्मातव्यम् इत्येवं मनुष्योपभोग्यपदार्थानां निर्माणं कार्यं स एव तव धर्मो भवति। स्वयं निर्माय अन्यस्मै दद्यात्। अन्यः एकं पदार्थं निर्माय मह्यं ददाति, अहं निर्माय तस्मै ददामि। एवं सर्वेषां नियमबद्धतया व्यवस्था भवेत्। तदर्थं कश्चन राजा भवति इति एतादृश व्यवस्था वर्णनं कुत्रचित् बैबल् कुराने अस्ति किम्? स राजा वदति, अहं जगन्निर्मितवान्, मयि विश्वासं कुरु। विश्वासे कृते किं भवति? अन्यग्रामम् अन्यदेशम् आक्रम्य तेषां सम्पदं त्वम् अपहर। एवम् अपहरणे अहं तव सहायं करोमि। युद्धं कुरु अपहर, युद्धं कुरु अपहर। तान् जनान् किमुच्यते? भृत्यान् कुरु, भृत्यानल दासान् कुरु। एवमेव बैबल् कुरानादिग्रन्थेषु उपदेशः दृश्यते। इयं तु चोरव्यवस्था। तेषां देवः एव चोरस्वयं। तेषां देवः चोरः, व्यवस्था चोरव्यवस्था। पश्य बैबल् कुरान् पश्य। अति पवित्रतया ते बैबल् कुरान् ग्रन्थं पठितुम् इच्छन्ति। तस्य चोररूपदेवं श्रद्धया भक्त्या च सेवकाः भक्ताः भूत्वा तं मतम् अनुष्ठातुम् इच्छन्ति। तत्र चोरव्यवस्था एव अस्ति। अत एव देशान्तरम् आक्रम्य तां पराजित्य अभिभूय इत्युक्ते दण्डयात्रा। अभिभवनम् इति इन्वेषन्। अभिभूय परदेशम् अभिभूय तस्य सम्पदम् अपहृत्य सुखम् अनुभवेत्, तांश्च भृत्यान् दासान् कुर्यात्। इयं व्यवस्था सर्वत्र बैबल् कुरानादिग्रन्थेषु दृश्यते। ते चोराः, असुराः। स्पष्टं वदामि, बहुधा ते ग्रन्थाः सर्वं स्पष्टतया उक्ताः। अत एव यत्र कुत्रचित् व्यवस्था अस्ति तेषां ब्रिटिश् पालनं चोरव्यवस्था, अमेरिका पालनं चोरव्यवस्था, पोप् पालनं चोरव्यवस्था। पोप् व्यवस्थायां किमस्ति? कथं कृषिकार्यं कथं परोपकारकार्यं कुत्रचिदपि नास्ति।
कथम अभिभवेत, कथम आक्रामेत, अन्य संपदम आक्रामेत, तम दासान् कुर्यात् स्वयं च सुखम अनुभवेत। एतदेव अस्ति सर्वत्र। कुरान् ग्रन्थे किमस्ति? युद्धं युद्धं युद्धम्, आक्रमणं, परसंपदः अपहरणम्, एतदेव सर्वत्र दृश्यते। ये केचन धर्माः नियमाः दृश्यन्ते, तेषां परस्परनियमाः कस्मिन् विषये? कथं सर्वे मिलित्वा परेषु दण्डयात्रां कुर्युः, परेषु युद्धं परैः युद्धं कुर्युः, तस्य धनं कथम् अपहरेयुः, अपहृतधनं परस्परं कथं वितरेयुः। वितरणं जानासि? डिस्ट्रिब्यूशन्। सो तत् अपहृतधनं कथं वितरेयुः, एतदेव वर्णितमस्ति कुरान् ग्रन्थे अथवा बैबल् ग्रन्थे। कथं युद्धं कुर्यात्, अन्यस्य अपहरेत्, तान् दासान् विदद्यात्, अपहृतधनं स्वजनेषु कथं वितरेत्। एतदेव तेषां धर्मः, मतं, रिलिजन् इत्यादिकं यदेव उच्यते। Alibaba 40 Thieves is a great story. What is there? किमपि नीति भक्ति धर्मः अस्ति किम्? सर्वत्र एवम् अभिभवनम् अपहरणम् अयमेव धर्मः तेषां व्यवस्थैव तथा। तेषां गाड् समाज सृष्टिकार्यमपि ಒಂದು अपहरण व्यवस्थैव। The whole principle is an aparana vyavastha, subjugating vyavastha, always create problem, invade, occupy, enslave, invade, rob and enslave. एतदेव व्यवस्था। ये केचन तत्र नियमाः सन्ति, ते समष्ट्या सुव्यवस्थिततया अन्यस्य उपरि आक्रमणाय, व्यवस्थितरूपेण आक्रमणाय नियमाः सन्ति। तत् अपहृतधनस्य व्यवस्थितरूपेण वितरणाय व्यवस्था अस्ति, तावदेव। माफिया गैंग मध्ये, चोराणां मध्ये ये व्यवस्था, ये नियमाः सन्ति, ते एव नियमाः तत्र दृश्यन्ते ಅಷ್ಟೇ। ಅದನ್ನೇ ಅವರು ಹೇಳ್ತಾರೆ, ಓ ನಮ್ಮ ಶಾಸ್ತ್ರದಲ್ಲಿ ಲಾ ಇದೆ, ಗ್ರೇಟ್ ಲಾ. ನಿಮ್ಮ ಹಿಂದೂ ಮತದಲ್ಲಿ ಲಾ ಇಲ್ಲ, ಗಾಡ್ ಇಲ್ಲ, ಗಾಡ್ ಇಸ್ ಎ ಬಾರ್ಬೇರಿಯನ್. ಹಿಂದೂಗಳೆಲ್ಲ ಮೂರ್ಖರು, ಅವಿವೇಕಿಗಳು, ಅವರ ಲಾನೇ ಇಲ್ಲ ಅಂತೆ. ಅವರಿಗೆ ಬೈಬ್ಲಿಕಲ್ ಲಾ, ಕುರಾನಿಕ್ ಲಾ, ಸಚ್ ಎ ಗ್ರೇಟ್ ಲಾ ಇದ್ದಂತೆ. ನಮ್ಮಲ್ಲಿ ಲಾ ಇಲ್ಲ, ಏನಿಲ್ಲ, ಅಸ್ತವ್ಯಸ್ತವಾಗಿದ್ದೀವಂತೆ. ಇದು ಎಜುಕೇಷನ್ ಸಿಸ್ಟಮ್ ಆ್ಯಂಡ್ ಅವರ್ ಹಿಂದೂಸ್ ಆರ್ ಬಿಕಮಿಂಗ್ ಡೇ ಬೈ ಡೇ ಬ್ರೇನ್ ವಾಶ್ಡ್. अतएव लोकपालानाम् अभावे लोकः सुव्यवस्थितं न तिष्ठति। एवं किल? अत्र पश्य, परिपालयितृवर्जिताः विनश्येयुः। कुत्रचिदपि इन्द्रादीनां विषये अपहरणमस्ति किम्? कुत्रचित्, क्वचिदेव कश्चन ऋषिः तपः आचरति, इंद्रः आगत्य तस्य विघ्नमाचरति। एवं इक तदेव गृहीत्वा, अहो तव देवः इन्द्रः अन्यस्य विघ्नमाचरति, ओ हिंदू धर्मं तु अतीव अतीव दुष्टधर्मः, तत्र पश्य तद्धर्मः एव नास्ति। साक्षात् इन्द्रः आगत्य तस्य तपोभङ्गं करोति। किमुच्यते तत् अप्सराः प्रेषयति, तस्य तपोभङ्गं करोति। एतदेव अतिविस्तरेण वर्णयित्वा अस्मत् धर्मः कथं नीचधर्मः इति प्रस्तोतुं प्रयतन्ते। अस्मज्जनानां विवेकः नष्टः, स्वयं विवेकं कर्तुम् असमर्थो जाताः। किन्तु पश्य, इन्द्रः तत्र परीक्षां करोति, अनन्तरं च आशिषः ददाति। अनन्तरं तपसि प्रलोभनेन
न प्रलोभितश्चेत् प्रलोभनेन आकृष्टो न भवति चेत् स्वकीय तपसि तिष्ठति चेत् तपसि स्थितश्चेत् अप्सरसां प्रयत्नेन न पराजितश्चेत् अप्सरादयो निर्गच्छन्ति इन्द्रादयो निर्गच्छन्ति अयं तपसि श्रेष्ठो भवति ब्रह्मदेवः आगत्य तस्य वरं ददाति अनन्तरं किमभूत् इति पूर्णकथां न पश्यन्ति आंशिकामेव कथां प्रस्तूय तस्य तात्पर्यं किमपि दुष्टतात्पर्यं गृह्णन्ति एवम् अस्मत् ग्रन्थानां दुष्टतया प्रदर्शनमेव तेषाम् अध्ययनं नाम हिन्दूधर्मः कथं नीचधर्मः इति प्रदर्शनायैव इति किमुच्यते प्रस्तोतुम् एव तेषां प्रयासः तेषाम् अध्ययनं ग्रन्थानां लेखनं पुनः पुनः मुद्रणं मुद्रापणं पुनः हिन्दुजनैरेव तस्य पाठनं हिन्दुजनाः एव तत् पाठ्यन्ते एवं सर्वं किमर्थं अस्माकं मनः किमुच्यते तत् शब्दः न लभ्यते अस्माकं बुद्धिनाशः यथा भवेत् तथा कुर्वन्ति दुर्बुद्धिं जनयन्ति बुद्धिनाशं कुर्वन्ति असत्यं सत्यमिव प्रचारं कुर्वन्ति सत्यं तु असत्यमिव वर्णयन्ति एवम् अस्तु नाम अस्मत् शास्त्रे लोकपालाः अत एव धर्ममाश्रित्य अस्मत् रिलीजन इस् अ धर्मः तेषां रिलीजन इति डाग्मा इत्युक्ते ಒಂದು माफिया गैंग्स ऐडियालजी इस् काल्ड डाग्मा तावदेव कश्चन माफिया गैंग चौराणां समुदायः अस्ति चोराणां समुदायेषु कश्चन अग्रीमेंट भवति तत् कश्चन नियमो भवति तस्य नायको भवति चौराणां नायः कमपि नियमं करोति तं नियमं सर्वे आचरन्ति एतादृश माफिया गैंग नियमः इस् ऐडियालजी कश्चन सिद्धान्तो अस्ति तावदेव तत्र धर्मो नास्ति इट इस् अ सिद्धान्तः इट इस् एन ऐडियालजी इट इस् अ पॉलिटिकल ऐडियालजी स एव डाग्मा उच्यते तत् श्रद्धादिजननाय तत् पवित्रतया वर्णयन्ति ओ ईश्वरः सृष्टवान् ईश्वरेण यदुक्तं यं कमपि किमुच्यते प्रवादिम् अवचित्य प्रवादिमुखेनैव स्वाभिप्रायं प्रकटयति ईश्वरः तेषाम् ईश्वरः प्रवादिमुखेनैव एकस्य प्रवादिमुखेन स्वाभिप्रायं प्रकटयति तदा सर्वे जनाः तस्य वाक्यमेव शृणुयुः श्रुत्वा तत् यथोक्तमेव आचरेयुः तद्यो नाचरति तत् उल्लङ्घते सः पीडितो भवेत् यो उल्लङ्घते कस्सः यो नियममाचरति स्वकीय संघ समुदायस्य सदस्यो भवति यो तस्य नियमम् उल्लङ्घते तो अस्मत् संघीयो न भवति अस्मत् सामुदायिकजनो न भवति अस्मत् सामुदायिकजनो न भवति सः परसंघीयः अथवा संघात् बहिर्जनः अस्मत् समुदायात् बहिर्जनः एवं मन्यन्ते ಅದರ್ಥವಾಗ್ತಾ ಇದೆ ಅಂದರೆ those who follow our laws he belongs to our group those who do not follow he belongs to is an outsider of our group so the groupism is there in them our group outsider group one who doesn't obey he is our enemy because he belongs to an outsider he is disobeying our group he is an outsider that's why ನಮ್ಮ caste annu they try to create as a one group against other they want to create our varna vyavastha अस्मत् वर्ण व्यवस्थायां विविध वर्णाः स्वतंत्र समुदायाः एकैकोपि समुदायः अन्य समुदायस्य विरोधार्थमेव उत्पन्नः इति तथा वर्णयन्ति ते because their vyavastha is like that alone Islam is one group and goes against Christian
क्रिस्टियन् एकः समुदायः अन्यसमुदायं विरुद्ध्यैव जीवति, अन्यस्य अपहरणं करोति, ते एव तत्रस्थ तेषां समुदायान्तर्गतजनाः एव एकरूपजनाः। यो अस्मत् नियमं पालयति स एव अस्मदीयजनः, नो चेत् परकीयजनः। अस्मदीयः परकीयः इति विभागः ते एव कुर्वन्ति। अस्माकं तथा नास्ति। विविधवर्गीयजनाः सर्वेपि वर्णाः मिलित्वा एकः समाजो भवति, एको व्यवस्था भवति। लोकः एकः एव, राष्ट्रम् एकं। विविधजनाः विविध अस्मत् वर्णे एवं परस्परविरोधो नास्ति, किन्तु ते तथा वर्णयन्ति। कुतः? तेषां तथैव अस्ति। एकरूप एव, सर्वेपि एकरूपश्चेत् एकसमुदायः। अस्माकं तु एकसमुदायः एकरूपः इति नास्ति। बहुमुखिनः बहुसमुदायाः सन्ति, समुदायाः विविधशाखोपशाखाः सन्ति, ते सर्वे मिलित्वा एकवृक्षवत् जीवन्ति। एकवृक्षवत् बहुशाखाः एकवृक्षवत् जीवन्ति। अथवा हस्तपादादि अङ्गवत् एक एव मनुष्यः बहु अवयवात्मको मनुष्यः यथा जीवति तथा अत एव ईश्वरस्य पुरुषः अस्माकं मॉडल। पुरुषः सहस्रशीर्षः पुरुषः, तत्र विविधपुरुषस्य अङ्गानि सन्ति। ब्राह्मणक्षत्रियवैश्यादयः, तत्र समुद्राः सन्ति, वृक्षाः सन्ति, पृथिवी पंचभूता सूर्यचन्द्रनक्षत्रादयः, ते सर्वे पुरुषशरीरस्य अवयवाः यथा भवन्ति तथा पुरुषसूक्ते वर्णितवत् समग्रमपि जगत्, निखिलमपि जगत्, निखिलजगतः अवयवाः पुरुषशरीरस्य अङ्गानिवत् जीवन्ति। परस्परसहकारेण पुरुषस्य अङ्गवत् जीवन्ति। अत एव अस्माकं मॉडल पुरुषवत् भवति। पुरुषसूक्ते यथा वर्णितं तथा पुरुष अङ्गानि। विविधवर्णाः विविध अवयवाः भवन्ति। अवयवाः परस्परसहकारेण कर्म कुर्वन्ति। लोकानामपि परस्पर सम्बन्धो भवति। परस्परं देवान् भावयतावेन ते देवा भावयन्तु वः। तत्र लोके स्वर्गादिलोके इंद्रादयो इंद्रवरुण अग्न्यादयो ये लोकाः सन्ति, ते लोकान् स्वकीय कर्मभिः तेषां तोषय, तान् तोषय, आराधय। यदा देवाः आराधिताः सन्तुष्टाः भवन्ति स्वकीय कर्मफलम् अत्र भूलोके अपि कर्मफलानि ददति, अनन्तरं स्वर्गसुखमपि ददति, स्वर्गभोगानपि ददति। एवं परस्पर साहाय्येन अभिवृद्धिं प्राप्नुता इति शास्त्रं वदति। तत्र ईश्वरजीवयोः परस्पर सहकारः अस्ति किम्? परस्पर अग्रीमेण्ट् एव अस्ति। एवं कुरु, नो चेत् तां थ्रेटन्स्, तर्जयति, नो चेत् अहं नरकं प्रेषयामि इति तर्जयति तत्र। बिकास् देर् इस् अ लाट् आफ् म्यूचुवल् डिस्बिलीफ्, परस्पर द्वेषः, परस्पर डिस्बिलीफ्। समथिंग लैक यारन्नो ಒಂದು ದೇಶ ಮೇಲೆ ದಾಳಿ ಮಾಡಿದಾಗ ಕಮಪಿ ದೇಶಂ ಆಕ್ರಮ್ಯ ತತ್ರ ಜನಾಃ ಪರಕೀಯ ಜನಾಃ ಭವಂತಿ। ಅಯಂ ನೂತನ ಆಕ್ರಾಮಕಂ ಸ್ವಕೀಯ ನಾಯಕತ್ವೇನ ನಾಂಗೀಕುರ್ವಂತಿ। ಯಥಾ ಬ್ರಿಟಿಷ್ ಜನः ಭಾರತದೇಶಂ ಆಕ್ರಮ್ಯ ಅಭಿಭೂಯ ಪಾಲಯಿತುಮಿಚ್ಛತಿ, ಅತ್ರಸ್ಥ ಜನः तं ನಾಯಕತ್ವೇನ ನಾಂಗೀಕುರ್ವಂತಿ। सः कथंचित् अत्र जनान् पालयेत्। कथं पालयेत्? बलात् पालयेत्। बलात् तान् किमुच्यते दासान् कृत्वा अभिभूय बलात् पालयति, पीडयन् पालयति। देयरफॉर पीडयन् पालनं यदस्ति तदेव तेषां मॉडल भवति। always they protest against the king and king also राजा अत्र राजा जनानां रञ्जकत्वात् राजा जनान् स्वपितृवत् पालयति, स्वकुटुम्बवत् परिवारवत् इति अस्मत् मॉडल अस्ति। अत एव राजा प्रजयोः परस्पर सम्बन्धः अत्यन्त प्रीतिजनकः। राजा अपि जनान् प्रीत्या पालयति, जनाः अपि राजनि विश्वासवन्तो श्रद्धावन्तो भवन्ति। अस्माकं मॉडल एव अन्यः, कुटुम्बवत् पालयति इति। तेषां मॉडल बलात् अभिभूय पालयति, प्रसह्य पालयति। प्रसह्य इत्युक्ते फोर्सिबली।
यथा ब्रिटिश् जनाः भारतीयान् अपालयन् तथा. That is their model. That's why wherever you go, all their countries are always problematic countries. Nowhere there is a peace. कुत्रचिदपि शान्तिः सामरस्यं नास्त्येव, सहकारो नास्त्येव, बलादेव कर्तव्यः. This is their model, their सृष्टि, their life, their society. This is their problem. Wherever they go, it is like this alone, forced doing. प्रसस्यैव कुर्वन्ति, बलात् कुर्वन्ति. अस्तु. This model, as long as we do not compare, यावत् तुलनां न करोति तावत् नावगम्यते. नावगम्यते. हैन्दवाः दासाः एव भवन्ति. बौद्धिकदासाः, दासबुद्धयः. बौद्धिकदासाः सी इंटेलेक्चुअली स्लेव्स, इंटेलेक्चुअल स्लेव्स. इति आङ्ग्लशब्दस्य यथावत् अनुवादः क्रियते चेत् बौद्धिकदासाः. इति संस्कृतभारती संस्कृतं भवति. बौद्धिकदासाः इति न वक्तव्यं, दासबुद्धयः. दासवत् बुद्धिः येषां ते दासबुद्धयः. दासबुद्धिः, दासबुद्धिः येषां ते दासबुद्धयः इति दासबुद्धयः इति. न तु बौद्धिकदासाः. दट् लुक्स् ए कृत्रिम संस्कृतम्. अदे परप्रत्ययनीयबुद्धिः, तत्तु दीर्घसमासः. दासबुद्धिः इति सरलशब्दः. परप्रेरित बुद्धिः, परप्रत्ययनेय बुद्धिः इति दीर्घसमासः. परप्रेरित बुद्धिः स्वयं विवेकरहितः. अतः परवश बुद्धिः, परप्रेरित बुद्धिः, परबुद्धिः, परबुद्धिरेव. परबुद्धिरपि तथैव भवति. परबुद्धिः परेषां बुद्धिः. परवशीभूता बुद्धिः, परवश बुद्धिः. मनुना उच्यते सर्वं परवशं दुःखं. परवशम् इत्युक्ते पराधीनं. पराधीनबुद्धयः. आर् इन् अनदर् वर्ड इस् पराधीनबुद्धयः. अष्टे. पराधीनबुद्धयः इति सिम्पल् एक्स्प्रेशन्. अस्तु. सो परिपालयितृवर्जिताः विनश्येयुः. अत्र परिपालकाः इत्युक्ते न तु प्रसस्यपालकाः. परस्पर सह अत्र सि देवानां मनुष्याणां परस्पर सम्बन्धो अस्ति. परस्पर उपकारेण जीवेत्. देवान् भावयतानेन ते देवा भावयन्तु वः. अनेन कर्मणा, अनेन यज्ञेन, यज्ञः कः? यज्ञः परस्पर सम्बन्धजनकः, परस्पर उपकाररूपो यज्ञः. The very yajna model is paraspara upakar. See how the Westerners created. Caste system is an oppressive system. It is a yajna model, purusha model. Yajna model paraspara sakara. No, it is an oppressive system. It is an oppressive. Caste system is oppressive. Whole Veda Purana, everything is oppressive. But British system, it is a saving us. Britishers came only to save us. Only Indian system is an oppressive. Brahmanas, Kshatriyas are oppressive. Brahmana, Kshatriyas oppressed the lower classes. But Britishers came to save them, love them. They loved them, took care of them. This is that education system. ಈ ಎಜುಕೇಷನ್ ಈಗಲೂ ಬಿಟ್ಟಿಲ್ಲ. ಬುದ್ಧಿಯಲ್ಲಿ ಹೀಗೆ ಇದೆ. మరి ಇದು ಯಾವಾಗ ಹೋಗ್ತದೋ ಆವಾಗ ಬುದ್ಧಿ ಬರುತ್ತೆ. BJP ಇದು ಬದಲಾಯಿಸು ಅಂದರೆ ಒಂದು ಕಾಮ ನಾವು ಚೇಂಜ್ ಮಾಡಲ್ಲ. ನಾವು ಒಂದೇ, ಎಲ್ಲರೂ ಒಂದೇ. ವಿ ಆರ್ ಆಲ್ ಯುನೈಟೆಡ್. RSS टीचर्स यूनिटी, वी आर ऑल वन. एक पूजा पद्धति अलग है, सब एक है. DNA तो एक है. ಈ ಮೂರ್ಖನಿಗೆ ಬುದ್ಧಿ ಇದೆಯಾ? ಸಾಸಿವೆ ಕಾಲಷ್ಟು ಬುದ್ಧಿ. एवमेव भाषन्ते. अस्तु नाम समयो जातः अल्लवे. अद्य तु एकमेव वाक्यमुक्तम्. इमेनु तु अम्बप्रभृतयो मया सृष्टाः लोकाः परिपालयितृवर्जिताः विनश्येयुः. परिपालकानां प्रयोजनं किम्? एतत्तु गीतायां वक्तव्यमासीत्, अत्रैव उक्तं मया. पुनः गीतापठनकाले केवलं श्लोकपठनेनैव स्पष्टो भविष्यति. एतत् सर्वं गीतायां वक्तव्यमासीत्. अत एव अग्रे गच्छामः. गीतापठनकाले तत्र वक्ष्यामि एतद् विस्तरेण. किन्तु यत्र यो उक्तः तत्रैव त्यजन्ति.
अस्मत् प्रस्थानत्रयी भाष्यस्य अध्ययनेन एकत्र उक्तो अर्थः अन्यत्र योजयेयुः जनाः विद्यार्थिनः, तदा अर्थः स्पष्टो भवति। एकत्र उक्तः अर्थः अन्यत्र यत्र अपेक्षितस्थले नीत्वा योजयेयुः। तत्रोक्तम् अत्र, अत्रोक्तं तत्र, एवं परस्परयोजनेन अवगच्छन्ति। समस्तप्रस्थानत्रयभाष्यं स्पष्टं भवत्येव, स्वयमेव स्पष्टं भवति। किन्तु अस्मज्जनाः वेस्टर्न् माडल् आनीय उपनिषदः व्याख्यातुम् इच्छन्ति, उपनिषदर्थं वेस्टर्न् माडल् इत्यनेन कर्तुम् इच्छन्ति। तदा सर्वः दुरर्थो भवति, कदर्थितो भवति। दुष्टार्थो भवति, स्पष्टार्थो न भवति। अस्तु नाम तस्मात् येषां रक्षणार्थं लोकान् इति लोकानां पालयितॄन् सृजै। देर्फोर् एतत् लोकरक्षणार्थं लोकानां लोकपालकान् सृजामि इति चिन्तयित्वा सृजति। अनन्तरं वाक्यं ह्यः पठिष्यावः। ओम शान्तिः शान्तिः शान्तिः। हरि ओम ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ ತತ್ಸತ್. ಒಂದು ಪಾಯಿಂಟ್ ಹೇಳ್ತೀನಿ, ಹೇಳಬಹುದಾ?